జయ శ్రీకృష్ణ భగవద్గీత పన్నెండో అధ్యాయం భక్తి యోగం అనుపఠనం చేస్తున్నాం ఓం శ్రీ పరమాత్మనే నమ శ్రీ పరమాత్మనే श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अथ द्वादशोऽध्यायः अर्जुन उवाच अर्जुन उवाच एवम् सततयुक्ताये भक्ता त्वाम् पर्युपासते एवं सततयुक्ता ये भक्तास्त्वाम् पर्युपासते ये चाप्यक्षरमव्यक्तन् तेषाङ्के योगवित्तमाः ये चाप्यक्षरमव्यक्तन् तेषाङ्के योगवित्तमाः श्रीभगवानुवाच श्रीभगवानुवाच मय्यावेश्य मनोयेमान् माया वेश्या मनो नित्ययुक्ता उपासते नित्ययुक्ता उपासते श्रद्धया परयोपेतास श्रद्धया परयोपेतास ते में योग्यतमा मताह ते में योग्यतमा मताह क्षरम अव्यक्तं पर्युपासते ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम चिन्त्यञ्च कूटस्थमचलन्ध्रुवम् सर्वत्र गम चिन्त्यञ्च कूटस्थमचलन्ध्रुवम् अन्यम् सर्वत्र समबुद्धयः सन्नियन्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूत हि रताः ते प्राप्नुवन्ति मामेव सर्वभूत हि रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् धिकरस्ते अव्यक्ता सतचेत अव्यक्ता हि गतिर्दुन देहवद्द्भिवाप्यव्यक्ता हि गतिर्दुखन देहवद्धिवाप्यते ये तो सर्वा कर्मा मई सन्न्य मत्परा ये तो सर्वाणी कर्मा मयि सन्स मत्परा अन्यन मान्ध्यायन्त उपासते अनन्येनैव योगेन मान्ध्यायन्त उपासते येषामहम् समुद्धर्ता मृत्युसंसारसागरात् तेषामहम् समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मह्या भवामि न चिरात् पार्थ

अभ्याचेप्य समर्दोसी मत कर्म परमो भवा मदर्थम अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि मदर्थम अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोसि कर्तुम् मध्योगमाश्रितः अथैतदप्यशक्तोऽसि कर्तुम् मध्योगमाश्रितः सर्वकर्मफलत्यागस्य

त्यागाच्छान्तिरनन्तरम् ध्यानात् कर्मफलत्यागस् त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारस् समदुःख सुख क्षमे निर्ममो निरहंकारस् समदुःख सुख क्षमे सन्तुष्टः सततं योगी यतात्मा दृढ निश्चयः सन्तुष्टः सततं योगी यतात्मा दृढ निश्चयः मय्यर्पितमनोबुद्धिर्यो मद्भक्तः स मे प्रियः मय्यर्पितमनोबुद्धिर् यो मद भक्तस्समें प्रिया हा यस्मानो द्विजते लोको लोकानो द्विजते चैया हा यस्मानो द्विजते लोको लोकानो द्विजते चैया हा हर्षा मर्शा मुक्तो यस्सचमें प्रिया हा हर्षा हर मर्शा मुक्तो यस्सचमें प्रिया हा आनपेक्षा गतव्यथा

भक्तिमान्यः समे प्रियः शुभाशुभपरित्यागी भक्तिमान्ये समे प्रियः समः च मित्रे च तथा तथामानापमानयोः समःशत्रौ च मित्रे च तथा तथामानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः <small> तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो येन केनचित् तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्तिरमतिर्भक्तिमान् मे प्रियो नरः अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदये यथोक्तं पर्युपासते

ओम तत्सदित श्रीमद भगवद गीता सुपनिषद सु ब्रह्म विद्यायाय योग शास्त्रे श्री कृष्णार्जुन संवाद भक्ति योगो नाम ओम श्री कृष्णार्पणमस्तु जय श्री जय श्री कृष्णा